ॐ अथ श्री लक्ष्मी हयग्रीवमङ्गलम् अशेषवेदरूपाय यथार्थ ज्ञानदायिने विद्यालक्ष्मी समेताय वाजिवक्त्राय मङ्गलम् पालने ज्ञानदाने च प्रवणादनिरुद्धतः आविर्भूताय वेदोऽर्थम् अश्वग्रीवाय मङ्गलम् स्वनाभिपद्मजायादौ सोपदिष्टः श्रुतिसमः स्थिरं पुनरदाद्योऽस्मै तुरङ्गास्याय मङ्गलम् मध्वाभान्मधुमब्विद्धो केटभं कठिनादपि कृत्वारिशिक्षिताजाय गन्धर्वास्याय मङ्गलम् पादव्यवस्था यत्रार्थ वशेनैव मृगात्मने यजुषे यज्ञरूपाय हयग्रीवाय मङ्गलम् यदुग्धीथस्वरत्रष्टौ द्वितीयो वेदापहारिणौ प्रणवोद्वीथरूपाय पुण्यहेशाय मङ्गलम् वामपुस्तकहस्तस्व भुजाश्लिष्टार आत्मने व्याख्यामुद्राण्यहस्ताय वाजिवक्त्राय मङ्गलम् शरद्धनस्तचन्द्राय पुण्डरीकस्थमूर्तये शङ्खचक्रधरायास्तु सैन्धवास्याय मङ्गलम् ज्ञानमृतघटीयन्त्र साक्ष्यचिन्मुद्रपाणये मुमुक्षाहेतुवीक्ष्याय मधुहन्त्रेस्तु मङ्गलम् यस्याक्षरसमाम्नायो यकारार्दिहलन्त्यवाक् मध्ये हयवरिसृष्टो हयास्यस्य मङ्गलम् अश्वदध्यङ्ग्यग्वल्क्य कश्यपादिस्तृताङ्ग्रये वैष्णवक्रतुष्टाय वाजिवक्त्राय मङ्गलम् रजोमूर्ते वृधुम्बाणिं कुर्वते सत्त्वहेतवे तमोमूर्तिं च सर्वज्ञं तुरगास्यस्य मङ्गलम् रामदेशितमार्गेण पाञ्चालेनार्चिताङ्ग्रये व्यासादिच्चप्यमन्त्राय वाजिकण्ठाय मङ्गलम् सर्वसूक्ष्मार्थविज्ञानं साधुव्याहारधारणे यन्मन्त्रजपतस्तस्मै हयग्रीवाय मङ्गलम् दशावतारयस्य स्युः पश्चात्यः वेदसां गुरोः हव्यकव्यभुजे तस्मै हयग्रीवाय मङ्गलम् श्रवणोदग्रकर्णाय श्रवणर्क्षोद्भवाय च श्रवणाग्रह्य वाग्दात्रे श्रीहयास्याय मङ्गलम् यत्कटाक्षकलालेश कलनात्स कलः स्वयमाविर्भवत्तस्मै शीर्षन्यस्वाय मङ्गलम् धर्माविरुद्धयोरर्थ कामयोरमृतस्य च हेतुं वाचं ददानाय हयग्रीवाय मङ्गलम् सर्वविद्याप्रतिष्ठान ब्रह्मविद्याप्रदायिने वागीश्वरेश्वरायास्तु वाजिवक्त्राय मङ्गलम् ज्ञानाय ज्ञानरूपाय ज्ञानिने ज्ञानदायिने सर्वोत्तमाय श्रीशाय हयग्रीवाय मङ्गलम् य इदं श्रीहयग्रीव मङ्गलं नियतं पठेत् विद्यावाग्धनवंसायुर्वृद्धिसौख्यानि सोऽश्नुते अशेषवेदरूपाय यथार्थ ज्ञानदायिने विद्यालक्ष्मी समेताय वाजिवक्त्राय मङ्गलम् पालने ज्ञानदाने च प्रवणादनिरुद्धतः आविर्भूताय वेदोऽर्थम् अश्वग्रीवाय मङ्गलम् स्वनाभिपद्मजायादौ सोपदिष्टः श्रुतिसमः स्थिरं पुनरदाद्योऽस्मै तुरङ्गास्याय मङ्गलम् मध्वाभान्मधुमब्विद्धो केटभं कठिनादपि कृत्वारिशिक्षिताजाय गन्धर्वास्याय मङ्गलम् पादव्यवस्था यत्रार्थ वशेनैव मृगात्मने यजुषे यज्ञरूपाय हयग्रीवाय मङ्गलम् यदुग्धीथस्वरत्रष्टौ द्वितीयो वेदापहारिणौ प्रणवोद्वीथरूपाय पुण्यहेशाय मङ्गलम् वामपुस्तकहस्तस्व भुजाश्लिष्टार आत्मने
व्याख्यामुद्राण्यहस्ताय वाजिवक्त्राय मङ्गलम् शरद्धनस्तचन्द्राय पुण्डरीकस्थमूर्तये शङ्खचक्रधरायास्तु सैन्धवास्याय मङ्गलम् ज्ञानमृतघटीयन्त्र साक्ष्यचिन्मुद्रपाणये मुमुक्षाहेतुवीक्ष्याय मधुहन्त्रेस्तु मङ्गलम् यस्याक्षरसमाम्नायो यकारार्दिहलन्त्यवाक् मध्ये हयवरिसृष्टो हयास्यस्य मङ्गलम् अस्वदध्यङ्यग्वल्क्य कश्यपादिस्तृताङ्ग्रये वैष्णवक्रतुष्टाय वाजिवक्त्राय मङ्गलम् रजोमूर्ते वृधुम्बाणिं कुर्वते सत्त्वहेतवे तमोमूर्तिं च सर्वज्ञं तुरगास्यस्य मङ्गलम् रामदेशितमार्गेण पाञ्चालेनार्चिताङ्ग्रये व्यासादिच्चप्यमन्त्राय वाजिकण्ठाय मङ्गलम् सर्वसूक्ष्मार्थविज्ञानं साधुव्याहारधारणे यन्मन्त्रजपतस्तस्मै हयग्रीवाय मङ्गलम् दशावतारयस्य स्युः पश्चात्यः वेदसां गुरोः हव्यकव्यभुजे तस्मै हयग्रीवाय मङ्गलम् श्रवणोदग्रकर्णाय श्रवणर्क्षोद्भवाय च श्रवणाग्रह्य वाग्दात्रे श्रीहयास्याय मङ्गलम् यत्कटाक्षकलालेश कलनात्स कलः स्वयमाविर्भवत्तस्मै शीर्षन्यस्वाय मङ्गलम् धर्माविरुद्धयोरर्थ कामयोरमृतस्य च हेतुं वाचं ददानाय हयग्रीवाय मङ्गलम् सर्वविद्याप्रतिष्ठान ब्रह्मविद्याप्रदायिने वागीश्वरेश्वरायास्तु वाजिवक्त्राय मङ्गलम् ज्ञानाय ज्ञानरूपाय ज्ञानिने ज्ञानदायिने सर्वोत्तमाय श्रीशाय हयग्रीवाय मङ्गलम् य इदं श्रीहयग्रीव मङ्गलं नियतं पठेत् विद्यावाग्धनवंसायुर्वृद्धिसौख्यानि सोऽश्नुते अशेष वेदरूपाय यथार्थज्ञानदायिने विद्यालक्ष्मी समेताय वाजिवक्त्राय मङ्गलम् पालने ज्ञानदाने च प्रवणादनिरुद्धतः आविर्भूताय वेदोऽर्थम् अश्वग्रीवाय मङ्गलम् स्वनाभिपद्मजायादौ सोपदिष्टः श्रुतिसमः स्थिरं पुनरदाद्योऽस्मै तुरङ्गास्याय मङ्गलम् मध्वाभान्मधुमब्विद्धो केटभं कठिनादपि कृत्वारिशिक्षिताजाय गन्धर्वास्याय मङ्गलम् पादव्यवस्था यत्रार्थ वशेनैव मृगात्मने यजुखे यज्ञरूपाय हयग्रीवाय मङ्गलम् यदुग्धीथस्वरत्रष्टौ द्वितीयो वेदापहारिणौ प्रणवोद्वीथरूपाय पुण्यहेशाय मङ्गलम् वामपुस्तकहस्तस्व भुजाश्लिष्टर आत्मने व्याख्यामुद्राण्यहस्ताय वाजिवक्त्राय मङ्गलम् शरद्धनस्तचन्द्राय पुण्डरीकस्थमूर्तये शङ्खचक्रधरायास्तु सैन्धवास्याय मङ्गलम् ज्ञानमृतघटीयन्त्र साक्ष्यचिन्मुद्रपाणये मुमुक्षाहेतुवीक्ष्याय मधुहन्त्रेस्तु मङ्गलम् यस्याक्षरसमाम्नायो यकारार्दिहलन्त्यवाक् मध्ये हयवरिसृष्टो हयास्यस्य मङ्गलम् अस्वदध्यङ्यग्वल्क्य कश्यपादिस्तृताङ्ग्रये वैष्णवक्रतुष्टाय वाजिवक्त्राय मङ्गलम् रजोमूर्ते वृधुम्बाणिं कुर्वते सत्त्वहेतवे तमोमूर्तिं च सर्वज्ञं तुरगास्यस्य मङ्गलम् रामदेशितमार्गेण पाञ्चालेनार्चिताङ्ग्रये व्यासादिच्चप्यमन्त्राय वाजिकण्ठाय मङ्गलम् सर्वसूक्ष्मार्थविज्ञानं साधुव्याहारधारणे
यन्मन्त्रा जपतस्तस्मै हयग्रीवाय मङ्गलम् दशावतार यस्य स्युः पश्चात्यः वेदसां गुरोः हव्यकव्यभुजे तस्मै हयग्रीवाय मङ्गलम् श्रवणोदग्रकर्णाय श्रवणर्क्षोद्भवाय च श्रवणाग्रह्य वाग्दात्रे श्रीहयास्याय मङ्गलम् यत्कटाक्षकलालेश कलनात्स कलः कलः स्वयमाविर्भवत्तस्मै शीर्षन्यस्वाय मङ्गलम् धर्माविरुद्धयोरर्थ कामयोरमृतस्य च हेतुं वाचं ददानाय हयग्रीवाय मङ्गलम् सर्वविद्याप्रतिष्ठान ब्रह्मविद्याप्रदायिने वागीश्वरेश्वरायास्तु वाजिवक्त्राय मङ्गलम् ज्ञानाय ज्ञानरूपाय ज्ञानिने ज्ञानदायिने सर्वोत्तमाय श्रीशाय हयग्रीवाय मङ्गलम् य इदं श्रीहयग्रीव मङ्गलं नियतं पठेत् विद्यावाग्धनवंशायुर्वृद्धिसौख्यानि सोऽश्नुते अशेष वेदरूपाय यथार्थज्ञानदायिने विद्यालक्ष्मी समेताय वाजिवक्त्राय मङ्गलम् पालने ज्ञानदाने च प्रवणादनिरुद्धतः आविर्भूताय वेदोऽर्थम् अश्वग्रीवाय मङ्गलम् स्वनाभिपद्मजायादौ सोपदिष्टः श्रुतिसमः स्थिरं पुनरदाद्योऽस्मै तुरङ्गास्याय मङ्गलम् मध्वाभान्मधुमब्विद्धो केटभं कठिनाद्वपि कृत्वारिशिक्षिताजाय गन्धर्वास्याय मङ्गलम् पादव्यवस्था यत्रार्थ वशेनैव मृगात्मने यजुखे यज्ञरूपाय हयग्रीवाय मङ्गलम् यदुग्धीथस्वरत्रष्टौ द्वितीयो वेदापहारिणौ प्रणवोद्वीथरूपाय पुण्यहेशाय मङ्गलम् वामपुस्तकहस्तस्व भुजाश्लिष्टर आत्मने व्याख्यामुद्राण्यहस्ताय वाजिवक्त्राय मङ्गलम् शरद्धनस्तचन्द्राय पुण्डरीकस्थमूर्तये शङ्खचक्रधरायास्तु सैन्धवास्याय मङ्गलम् ज्ञानमृतघटीयन्त्र साक्ष्यचिन्मुद्रपाणये मुमुक्षाहेतुवीक्ष्याय मधुहन्त्रेस्तु मङ्गलम् यस्याक्षरसमाम्नायो यकारार्दिहलन्त्यवाक् मध्ये हयवरिश्लिष्टो हयास्यस्य मङ्गलम् अश्वदध्यङ्ग्वल्क्य कश्यपादिस्तृताङ्ग्रये वैष्णवक्रतुष्टाय वाजिवक्त्राय मङ्गलम् रजोमूर्ते वृधुम्बाणिं कुर्वते सत्त्वहेतवे तमोमूर्तिं च सर्वज्ञं तुरगास्यास्य मङ्गलम् रामदेशितमार्गेण पाञ्चालेनार्चिताङ्ग्रये व्यासादिच्चप्यमन्त्राय वाजिकण्ठाय मङ्गलम् सर्वसूक्ष्मार्थविज्ञानं साधुव्याहारधारणे यन्मन्त्रा जपतस्तस्मै हयग्रीवाय मङ्गलम् दशावतार यस्य स्युः पश्चात्यः वेदसां गुरोः हव्यकव्यभुजे तस्मै हयग्रीवाय मङ्गलम् श्रवणोदग्रकर्णाय श्रवणर्क्षोद्भवाय च श्रवणाग्रह्य वाग्दात्रे श्रीहयास्याय मङ्गलम् यत्कटाक्षकलालेश कलनात्स कलः कलः स्वयमाविर्भवत्तस्मै शीर्षन्यस्वाय मङ्गलम् धर्माविरुद्धयोरर्थ कामयोरमृतस्य च हेतुं वाचं ददानाय हयग्रीवाय मङ्गलम् सर्वविद्याप्रतिष्ठान ब्रह्मविद्याप्रदायिने वागीश्वरेश्वरायास्तु वाजिवक्त्राय मङ्गलम् ज्ञानाय ज्ञानरूपाय ज्ञानिने ज्ञानदायिने सर्वोत्तमाय श्रीशाय हयग्रीवाय मङ्गलम् य इदं श्रीहयग्रीव मङ्गलं नियतं पठेत्
विद्यावाग्धनवंसायुर्वृद्धिसौख्यानि सोऽश्नुते अशेष वेदरूपाय यथार्थज्ञानदायिने विद्यालक्ष्मी समेताय वाजिवक्त्राय मङ्गलम् पालने ज्ञानदाने च प्रवणादनिरुद्धतः आविर्भूताय वेदोऽर्थम् अश्वग्रीवाय मङ्गलम् स्वनाभिपद्मजायादौ सोपदिष्टः श्रुतिसमः स्थिरं पुनरदाद्योऽस्मै तुरङ्गास्याय मङ्गलम् मध्वाभान्मधुमब्विद्धो केटभं कठिनादपि कृत्वा ऋषिक्षिताजाय गन्धर्वास्याय मङ्गलम् पादव्यवस्था यत्रार्थ वशेनैव मृगात्मने यजुखे यज्ञरूपाय हयग्रीवाय मङ्गलम् यदुग्धीथस्वरत्रष्टौ द्वितीयो वेदापहारिणौ प्रणवोद्वीथरूपाय पुण्यहेशाय मङ्गलम् वामपुस्तकहस्तस्व भुजाश्लिष्टार आत्मने व्याख्यामुद्राण्यहस्ताय वाजिवक्त्राय मङ्गलम् शरद्धनस्तचन्द्राय पुण्डरीकस्थमूर्तये शङ्खचक्रधरायास्तु सैन्धवास्याय मङ्गलम् ज्ञानमृतघटीयन्त्र साक्ष्यचिन्मुद्रपाणये मुमुक्षाहेतुवीक्ष्याय मधुहन्त्रेस्तु मङ्गलम् यस्याक्षरसमाम्नायो यकारार्दिहलन्त्यवाक् मध्ये हयवरिसृष्टो हयास्यस्य मङ्गलम् अश्वदध्यङ्ग्यग्वल्क्य कश्यपादिस्तृताङ्ग्रये वैष्णवक्रतुष्टाय वाजिवक्त्राय मङ्गलम् रजोमूर्ते वृधुम्बाणिं कुर्वते सत्त्वहेतवे तमोमूर्तिं च सर्वज्ञं तुरगास्यस्य मङ्गलम् रामदेशितमार्गेण पाञ्चालेनार्चिताङ्ग्रये व्यासादिच्चप्यमन्त्राय वाजिकण्ठाय मङ्गलम् सर्वसूक्ष्मार्थविज्ञानं साधुव्याहारधारणे यन्मन्त्रा जपतस्तस्मै हयग्रीवाय मङ्गलम् दशावतारयस्य स्युः पश्चात्यः वेदसां गुरोः हव्यकव्यभुजे तस्मै हयग्रीवाय मङ्गलम् श्रवणोदग्रकर्णाय श्रवणर्क्षोद्भवाय च श्रवणाग्रह्य वाग्दात्रे श्रीहयास्याय मङ्गलम् यत्कटाक्षकलालेश कलनात्स कलः कलः स्वयमाविर्भवत्तस्मै शीर्षन्यस्वाय मङ्गलम् धर्माविरुद्धयोरर्थ कामयोरमृतस्य च हेतुं वाचं ददानाय हयग्रीवाय मङ्गलम् सर्वविद्याप्रतिष्ठान ब्रह्मविद्याप्रदायिने वागीश्वरेश्वरायास्तु वाजिवक्त्राय मङ्गलम् ज्ञानाय ज्ञानरूपाय ज्ञानिने ज्ञानदायिने सर्वोत्तमाय श्रीशाय हयग्रीवाय मङ्गलम् य इदं श्रीहयग्रीव मङ्गलं नियतं पठेत् विद्यावाग्धनवंसायुर्वृद्धिसौख्यानि सोऽश्नुते इति श्री लक्ष्मी हयग्रीव मङ्गलं सम्पूर्णम्।